ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हल्सन्धिप्रकरणे भवामः। अस्य हल्सन्धिप्रकरणस्य अस्माकं क्रमे 12 पाठः गतपाठः प्रवृत्तः। तस्मिन् 12 पाठे तत्र अस्माभिः कस्कादिषु च इति सूत्रं पठितं। तस्मिन् सूत्रे तत्र नाम तत्र यः गणः चर्च्यते तस्मिन् गणे के शब्दाः पठ्यन्ते ते शब्दाः दृष्टाः। ततः जिह्वामूलीयविधानम् अपि च उपद्मानीयविधानं येन सूत्रेण कुप्पोः कफ्पौ च इत्यनेन क्रियते तस्य अयम् अपवादः भवति। तेन विधीयमानस्य पाक्षिकस्य विसर्गस्यापि अयम् अपवादः भवति इति आरम्भे मूले एव उक्तं। ततः परं तत्र सूत्रार्थः दृष्टः, वाक्यद्वयापन्नः सूत्रार्थः अत्र दृष्टः। इति एषु इणः उत्तरस्य विसर्गस्य शः स्यात् इति, अन्यस्य तु सः, नाम यः इणः उत्तरतः नास्ति तस्य तु सः सकारादेश एव भवति इति। तेन अस्माभिः तत्र कांस्कान्, कस्कः, कौतस्कुतः, सर्पिष्कुण्डिका, धनुष्कपालम् इत्यादीनां प्रयोगाणां सिद्धिः कृता। एतेषु तत्र यस्मात् परतः, नाम इणः परतः यः विसर्गः तस्य तु षत्वं विहितम्, इणः परतः न यः विसर्गः इणभिन्नात् परतः तस्य तु सत्वम् एव विहितम्। ततः परं तत्र संहितायाम् इति अधिकारसूत्रं पठितम्। अष्टाध्याय्यां क्व तद्भवति, क्व यावत् तस्य अधिकारो भवति, किमर्थञ्च अत्र सूत्रं पठितम् इति व्याख्यातुः दृष्ट्या तत्र अस्माभिः विचारणा कृता। स्वकीयमपि अभिमतं तत्र अत्र उपस्थापितं संहितायाम् इति अधिकारारम्भविषये इति। ततश्च एतावान् विषयः गतपाठस्य अन्तिमा पङ्क्तिः व्याख्यायाः इत्थम् आसीत्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। यद्यप्येतद् इको यणचि इत्यत्रैव वक्तव्यं तथापि सूत्रक्रमानुरोधादिहोक्तं नाम अत्र उक्तम् इति। इतः अग्रे अस्माभिः पठनीयं वर्तते। वस्तुतः अग्रिमं सूत्रमेव अस्माभिः तत्र पठनीयं वर्तते। एवञ्च हल्सन्धिप्रकरणस्यास्य अयं 12 पाठः आसीत्। अद्य तावत् 13 पाठः अस्य प्रकरणस्य भवति तत्र आरब्धः। तर्हि अग्रे सूत्रं पश्यामः। अग्रे सूत्रं वर्तते एवं। छे च सूत्रे 2 पदे। छे इति सप्तमी विभक्तेः एकवचनं भवति, च इति तु अव्ययपदं भवति। तत्र ह्रस्वस्य पितिकृति तुक् इत्यस्मात् सूत्रात् तुक् इति अनुवर्तते। अष्टाध्याय्यां यदि षष्ठम् अध्यायं तस्य प्रथमे पादे 270तमं सूत्रं पश्यामः। ततः पूर्वं ह्रस्वस्य पितिकृति तुक् इति भवति। तस्मात् तुक् इति पदस्य अनुवर्तनं भवति। संहितायाम् इति अधिकारः तु वर्तते एव।
तदाह किमाह ह्रस्वस्य इति तत्र उच्यते। सूत्रार्थः मूले ह्रस्वस्य छे परे तुगागमः स्यात् संहितायाम् इति। ह्रस्वः वर्णः कः भवति इति वयं जानीमः। छे परे नाम तस्मात् यदि छकारः परतः भवति तदा तुगागमः भवति, नाम तस्य ह्रस्वस्य तुगागमः भवति, ततः परतः छकारः अपेक्षितः। तुक् भवति कित्, अतः कित्वात् तस्य ह्रस्वस्य अन्तावयवः भवति इति एतं विषयं व्याख्याता कथयन् अस्ति। किं कथयति सः? तुकः ककारः इत्, नाम तस्मिन् यः ककारः सः इत् संज्ञकः वर्तते। उकारः उच्चारणार्थः, तत्र विद्यमानः उकारः तु उच्चारणाय वर्तते केवलः। कित्वात् ह्रस्वस्य अन्तावयवः, समीचीनम्, अर्थात् आद्यन्तौ टकितौ इति अनुशासनात्। ततः सूत्रार्थः उक्तः एव ह्रस्वस्येति, ह्रस्वस्य छे परे तुगागमः स्यात् संहितायाम् इति। अस्तु, अग्रे किं कथयति? स्वस्य छाया इति षष्ठी समासे। रूपं किं साधनीयम् अस्माभिः? तत्र स्वच्छाया इति रूपम्, एवं किल? तत्र विग्रहः स्वस्य छाया स्वच्छाया, स्वस्य छाया इत्यत्र षष्ठी समासः भवति। षष्ठी इत्यनेन सूत्रेण सुब्लुकि अर्थात् अलौकिकविग्रहः तत्र स्थाप्यते। स्व ङस् छाया सु इत्यवस्थायां सुपोः लुक् भवति, स्वछाया इति अवशिष्यते। तत्र कथयति वकाराद् अकारस्य तुकि, नाम अत्र वकारात् परतः यः अकारः अस्ति ह्रस्वः स्व इत्यत्र, तस्य तुक् भवति। अग्रे कथयति स्वतछाया इति स्थिते, नाम स्वतछाया इति लभ्यते, वस्तुगत्या प्रक्रियाक्रमं दर्शयति। नाम अत्रैव यद्यपि स्वतछाया इत्यवस्थायां स्तोः श्चुनाश्चुः इत्यनेन सूत्रेण तकारस्य स्थाने चुत्वं भवितुम् अर्हति। नाम साक्षात् अत्रैव चुत्वं यदि कुर्मः, श्चुत्वं यदि कुर्मः, स्तोः श्चुनाश्चुः, तर्हि अत्रैव तकारस्य स्थाने चकारः लब्धः भवति, स्वच्छाया इति रूपं सिद्धं भवति। परन्तु वस्तुगत्या अत्र प्रक्रियाक्रमः शास्त्रीयः कश्चन भिन्नः भवति। रूपं तु इदमेव लप्स्यते, परन्तु तत्र सर्वमपि सिद्धासिद्धत्वविचारं बाध्यबाधकादिविचारं सर्वं यदा विचारयामः तदा शास्त्रस्य तत्र कश्चन विशिष्टः क्रमः अत्र भवति उपलब्धः। समीचीनं। तत्र कथयति व्याख्याता तदेव इति स्थिते वस्तुगत्या प्रक्रियाक्रमं दर्शयति। कथं दर्शयति? तदर्थम् इदानीम् अष्टाध्यायी अपि पुरतः स्थापनीयं। तस्य सूत्रस्य दर्शनमपि अष्टाध्याय्यां कुर्वद्भिः गन्तव्यम्। अपि च तत्तत् सूत्रं क्व वर्तते इत्यपि सम्यक्तया विचारणीयं। किम् असिद्धं भवति, किं सिद्धं भवति इत्यादि सर्वं कथयति मूले श्चुत्वस्य इत्यादिना। उक्तवान् खलु मूले श्चुत्वस्य असिद्धत्वात् जष्ट्वेन दः इति, एवं खलु? तत्र श्चुत्वविधायकं सूत्रं किं? स्तोश्चुनाश्चुः। क्व तद्वर्तते? अष्टमाध्यायस्य चतुर्थपादस्य 40 सूत्रं वर्तते। तद् कस्य दृष्टौ असिद्धं भवति इति चेत् जष्ट्वस्य दृष्टौ। जष्ट्वं क्व वर्तते? अष्टमाध्यायस्य 2. पादे अस्ति तद्,
नवत्रिंशं सूत्रं झलां जशोन्ते। प्रतिपाद्याम् अपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं। तर्हि प्रकृते श्चुत्वस्य असिद्धत्वं भवति, तस्य असिद्धत्वात् आदौ तत्र जष्ट्वं प्रवर्तते, अतः दकारः लभ्यते। सम्यक्। का स्थितिः आगता? स्वद् छाया। स्थितिं लिखन्तः गच्छन्तु, काचित् स्पष्टता भविष्यति। स्वद् छाया। तदनन्तरं किं कथयति व्याख्याता? श्चुत्वेन ज इत्यन्तेन। तत्र अग्रिमं वाक्यं मूले पश्यन्तु इति वदन् अस्ति। किं मूले किम् उक्तं? ततः चर्त्वस्य असिद्धत्वात् पूर्वं श्चुत्वेन चः। का स्थितिः अस्ति अधुना लब्धा वर्तते अस्माकं सविधे? स्वद् छाया। दकारः अस्ति अन्ते इदानीं। स्वद् छाया। तत्र कथयति चर्त्वस्य असिद्धत्वात् पूर्वं श्चुत्वेन चः। अत्र खरिच इति चर्त्वविधायकं सूत्रं। खरिपरझलां चरः स्युः। क्व अस्ति तत् सूत्रम्? अष्टमाध्यायस्य चतुर्थपादस्य पञ्चपञ्चाशं तत् सूत्रं भवति। सम्यक्। श्चुत्वं क्व वर्तते? तस्मिन्नेव पादे चत्वारिंशं सूत्रं भवति। तर्हि पूर्वं शास्त्रं किं? श्चुत्वं। परशास्त्रं किं? खरिच। अतः प्रकृते खरिच इति प्राप्ते असिद्धत्वात् तस्य निवारणं भवति। स्तोश्चूनाश्चु इत्यनेन श्चुत्वं भवति। अतः स्वद् छाया इत्यवस्थायां तस्य दकारस्य स्थाने, तथा तृतीयस्थानीयः तवर्गे, तस्य स्तोश्चूनाश्चुः इत्यनेन श्चुत्वं भवति। च छ ज तस्य स्थाने जकारः आगच्छति। का स्थितिः लब्धा? स्वज छाया इति स्थितिः लब्धा। स्वज ज इति एवं खलु। च छ ज च वर्ग तृतीयः। स्वज छाया इति स्थितिः लब्धा। समीचीनं। तत्र अग्रे कथयति मूले पश्यन्तु। तस्य चर्त्वेन चः। अधुना चर्त्वम् अत्र सावकाशं। केन? खरिच। खरिपरे झलां चरः स्युः। खरिच इत्यनेन सूत्रेण अधुना अस्य जकारस्य स्थाने चकारः आगच्छति। का स्थितिः लभ्यते? स्वच् छाया इति स्थितिः लभ्यते। स्वच् छाया इत्यत्र कथयति व्याख्याता। पश्यन्तु। ननु स्वच् छाया इति स्थिते तुको ह्रस्वावयवत्वात्, नाम तुकः ह्रस्वस्य अवयवः एषः। कः? नाम चकारः यः लब्धः वर्तते। तुकः सकाशादेव खलु सः लब्धः। अतः तत्र कथयति ननु स्वच् छाया इति स्थिते तुको ह्रस्वावयवत्वात् पदान्तात्, पदस्य अन्ते अस्ति, तत्स्थानिकचकारस्य, एवं खलु। नाम तत्र तुक् स्थानी अस्ति कस्य? चकारस्य खलु। यः अधुना लब्धः वर्तते अस्माकं सविधे चर्त्वं कृत्वा। स्वच् छाया इत्यत्र चोह्कु इति कुत्वं स्यात्। नाम चोह्कु इत्यनेन सूत्रेण कुत्वं स्यात् इति। स्वच् चकारस्य कुत्वं यदि जातं तर्हि ककारः तस्य स्थाने आगमिष्यति। स्वक् छाया इति भविष्यति। परन्तु तत्तु अनिष्टम्। अपेक्षितं किं? स्वच् छाया इत्येव अपेक्षितम्। अतः तत्र कथयति श्चुत्वस्येति समाधानं कथयति। मूले पश्यन्तु। श्चुत्वस्य असिद्धत्वात् चोह्कु इति कुत्वं न। श्चुत्वं क्व वर्तते? तत्र स्तोश्चूनाश्चु इत्यत्र अष्टमाध्यायस्य चतुर्थपादस्य चत्वारिंशं सूत्रं खलु। चोह्कुः इति कुत्र क्व वर्तते इति चेत् अष्टमाध्यायस्य द्वितीयपादस्य 30 सूत्रं। तर्हि पूर्वशास्त्रं किं वर्तते? चोह्कु इति अस्ति। परशास्त्रं किं वर्तते? श्चुत्वं वर्तते। तर्हि प्रकृते स्तोश्चूनाश्चुः इत्यनेन यत्कृतं चुत्वं तत् चोह्कुः इत्यस्य दृष्टौ असिद्धं वर्तते खलु। स्वदछाया इत्यवस्थायां खलु कृतम् आसीत् श्चुत्वं। जकारः लब्धः आसीत्।
तदनन्तरं तस्य खरिच इत्यनेन चकारः कृतः आसीत् वा न वा? अतः प्रकृते श्चुत्वस्य असिद्धत्वात्, नाम श्चुत्वम् एव न पश्यति कः, चोः इति वा न वा? अतः श्चुत्वम् एव न पश्यति, तर्हि कुत्वं कस्य वा करिष्यति? श्चुत्वं न पश्यति तर्हि तत्र का स्थितिः अस्ति? स्वद् कु इति एतामेव स्थितिं पश्यति एषः कः, चोः कुः। दकारस्य तु कुत्वं न विधीयते तेन। अतः श्चुत्वाभावे श्चुत्वम् एव नास्ति यदि, तर्हि तत्र चर्त्वमपि न भवति। चर्त्वं यदि नास्ति तर्हि तस्य स्थाने तत् चर्त्वेन लब्धस्य चकारस्य स्थाने कुत्वम् अपि चोः कुः इति सूत्रं कर्तुं न शक्नोति असिद्धत्वात्। अतः स्वचछाया इत्यत्र चकारस्य कुत्वं न शङ्कनीयम्। अतः स्वच्छाया इत्येव भवति इति। एषः शास्त्रीयः कश्चन क्रमः अत्रैव उदाहरणान्तरमुक्तं। शिवच्छाया, शिवस्य छाया शिवच्छाया, तत्रापि सर्वा प्रक्रिया यथावत् बोध्या। यद्यपि साक्षात् शिवत् छाया इत्यत्र यदि श्चुत्वं कुर्मः तदापि तकारस्य चकारः लभ्यते, परन्तु वस्तुगत्या शास्त्रीयः क्रमः तु एषः। सिद्धासिद्धत्वविचारपूर्वकम् अस्माभिः तत्र प्रवर्तनीयं भवति इति एतावान् विशेषः तत्र छे च इति सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति आङ् माङोश्च इति। विग्रहः अत्र द्रष्टव्यः। आङ् माङोः, आदौ पदच्छेदः आङ् माङोः इति। तत्र षष्ठीविभक्तेः द्विवचनं भवति। च इति अव्ययपदं भवति। तत्र व्याख्याता कथयति। ततः पूर्वं विग्रहं पश्यामः। आङ् च माङ् च आङ् माङौ, तयोः आङ् माङोः इतरेतर योगद्वन्द्वः अत्र भवति। एवं खलु? तत्र कथयति छे तुगित्यनुवर्तते, अर्थात् छे च इत्यस्मात् छे इति अनुवर्तते। ह्रस्वस्य पितृ तुक् इत्यस्मात् सूत्रात् तुक् इति च अनुवर्तते। तदाह एतयोरिति, नाम तत्र मूलसूत्रार्थं पश्यन्तु। एतयोः नाम कयोः? आङ् माङोः। आङ् इत्यस्य यः आ अवशिष्यते तस्य, माङ् इत्यस्य यः मा अवशिष्यते तस्य छे परे तुक् स्यात्। नाम ततः परतः यदा छकारः भवति तदा तस्य तुगागमः भवति इत्यर्थः। समीचीनम् इति सूत्रार्थः। व्याख्याता किं कथयति? ननु दीर्घात् इत्येव सिद्धे किमर्थम् इदम् इत्यत आह। अस्माभिः अग्रे एकं सूत्रं पठिष्यते दीर्घात्। तेन किमुच्यते? दीर्घात् छे परे तुक् स्यात्। तर्हि आङः अवशिष्टः आ दीर्घः एव खलु। माङः च अनुबन्धविनिर्मुक्तः अवशिष्टः मास्, तत्रापि दीर्घः अन्ते अस्ति एव। तस्य तुगेव कर्तव्यः। सः तु अग्रे पठिष्यमाणेन सूत्रेण दीर्घात् इत्यनेन एव वक्तुं शक्यः। का आवश्यकता अस्य सूत्रस्य? अतः कथयति पदान्ताद्वा इति विकल्पापवादः इति। नाम तत्र अग्रे वक्ष्यते, मूले पश्यन्तु, पदान्ताद्वा इति विकल्पापवादः। नाम तत्र मूले, नाम तत्र अग्रे दीर्घात् इत्यस्य विकल्पः एकः वक्ष्यते। कः? पदान्ताद्वा। नाम यदि सः दीर्घवर्णः पदस्य अन्ते भवति तर्हि तस्मात् विकल्पेन तत्र तस्य विकल्पेन तुगागमः स्यात्। तादृशः विकल्पः अग्रे वक्ष्यते। तत् सूत्रमेव वर्तते पदान्तात् वा। अचिरेण अस्माभिः पठिष्यते अत्रैव प्रकरणे।
तस्य अत्र प्राप्तिः न स्यात्। नाम एषः आङ् यदि क्वचित् पदस्य अन्ते वर्तते अथवा माङ् इति क्वचित् पदस्य अन्ते वर्तते, तर्हि अत्र तुक् विकल्पः न स्यात्, परन्तु नित्यमेव तुक् स्यात् इति एतदर्थम् आङ् माङोश्च इति सूत्रं पृथक्तया कृतम् इति एतदर्थम् अस्य सूत्रस्य प्रयोजनम् अस्ति। अतः दीर्घात् इत्यनेन एव, दीर्घात् पदान्ताद् वा इत्यनेन एव तत्र अस्य निर्वाहः न भवितुम् अर्हति, अथवा दीर्घात् इत्यनेन एव अत्र तुगागमस्य निर्वाहः न कर्तव्यः। यतः दीर्घात् इत्यस्य नियामकस्य पदान्ताद् वा अथवा इत्यस्य विकल्पस्य पदान्ताद् वा इत्यस्य निवृत्त्यर्थम् अस्य सूत्रस्य आरम्भस्य प्रयोजनम् अस्ति इत्युच्यते। समीचीनम्। अग्रे कथयति, उक्तम्, अग्रे उदाहरणानि ददाति, सङ्केतयति व्याख्याता। आच्छादयति माच्छिदत् तुकि पूर्ववत् प्रक्रिया, अर्थात् आच्छादयति तत्र आङ् इति पूर्वकं छादयति इति क्रियापदं भवति। छद धातोः तत्र णिचि छादयति इति, तर्हि तत्र आङ् इत्यत्र आङ् पूर्वं वर्तते किल, तस्मात् परतः छादयति इति पदं वर्तते, तस्य आद्यः वर्णः भवति छकारः। अतः तस्य छकारस्य स्थाने तत्र नैव तस्मिन् छकारे परतः अस्य आङः तुगागमः भवति। स च कित्वात् अन्तावयवः आत् छादयति। अन्या सर्वापि प्रक्रिया पूर्ववदेव, अर्थात् श्चुत्वस्य असिद्धत्वात् चष्ट्वेन दः, ततश्चर्तत्वात् चर्त्वस्य असिद्धत्वात् श्चुत्वेन जः, ततः चर्त्वेन चः, ततः श्चुत्वस्य असिद्धत्वात् चोः को इति कुत्वं न इत्यादि यथा अस्माभिः पूर्वं विचारः कृतः सः अत्र यथावत् भवति इति। अर्थात् अन्ते तकारस्य चकारः लभ्यते, आच्छादयति इति रूपं सिद्धं भवति। द्वितीयम् उदाहरणं, माङः उदाहरणं दत्तं, माच्छिदत् इति। तत्र नाम माच्छिदत् इत्यत्र माङ् इति भवति। माङ् इति एकम् अव्ययं भवति, निषेधवाचकं, तस्य मा इति अवशिष्यते। तत्र अच्छिदत् इति वस्तुतः लुङ्लकारस्य प्रयोगः भवति। तस्य तदेव अच्छिदत् इति यः लुङ्लकारस्य प्रयोगः भवति, तत्र यदा वयं माङः उपप्रयोगं कुर्मः तदा तस्य लुङ्लकारस्य अकारः न श्रूयते। सः अकारः वस्तुतः अडागमः भवति। लुङ् लङ् लृङ् क्षबुडुदात्तः इति एकं सूत्रम् अग्रे पठिष्यते। अडागमः सः भवति, अतः माङः योगे सः अडागमः तत्र न भवति, अतः मा छिदत् इत्येव श्रूयते। यथा मा भूत् इति कथयामः खलु, भूत् इति किम् अस्ति तत्र, वस्तुतः लुङ्लकारः सः अभूत् इति। तथापि माङः योगे तस्मिन् अडागमः न भवति, अकारः न श्रूयते तस्य क्रियापदस्य, अतः एव वदामः मा भूत्। तादृशमेव इदमपि क्रियापदम् अस्ति, मा छिदत् इति। तर्हि मा छिदत् इत्यवस्थायाम् आङ्माङोश्च इत्यनेन छकारे परतः अस्य माङः ङकारस्य इति संज्ञा भवति, मा अवशिष्यते। तद् एकम् अव्ययं वर्तते, निषेधवाचकम्। अर्थात् मा आच्छादय इति अर्थः अस्य, अथवा भिन्नाः अपि अर्थाः भवितुम् अर्हन्ति। यतः अयं लुङ्, माङः योगे विहितः लुङ् सर्वलकारापवादः भवति इति अग्रे पठिष्यते। नाम प्रसङ्गानुसारम् अत्र तत्तल्लकारस्य अर्थग्रहणं कर्तुं शक्यते, तत्सर्वम् अग्रे पठिष्यते। अस्तु, तर्हि मा छिदत् इत्यवस्थायां मा इत्यत्र यः वर्तते आकारः, तस्य आङ्माङोश्च इत्यनेन तुगागमः, अतः मा
त छिदत् अन्या सर्वापि प्रक्रिया पूर्ववदेव तत्र जष्ट्वं ततः श्चुत्वं ततः चर्त्वं सम्यक् ततः चकारः अत्र लभ्यते माच्छिदत् इति रूपं सिद्धं भवति सम्यक् तदेव कथितवान् व्याख्याता तुकि पूर्ववत् प्रक्रिया नाम तुकि सति प्रक्रिया पूर्ववदेव अत्र अस्माभिः ज्ञेया इति समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठिष्यामः। तुगागम विधायकानि एव इमानि सूत्राणि अत्र अस्माभिः त्रिचतुराणि पठ्यमानानि वर्तन्ते। अतः तत्रैव तुक् प्रकरणस्य एव अग्रिमं सूत्रं भवति दीर्घात् इति। दीर्घात् इत्यत्र एकमेव पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं तद्भवति। छे तुगित्यनुवर्तते अर्थात् छे च इत्यस्मात् छे ह्रस्वस्य पितिकृति तुक् इत्यस्मात् तुक् इति च अनुवर्तते। तदाह दीर्घात् छे परे तुक् स्यात् इत्यादिना मूले दीर्घात् छे परे तुक् स्यात् इति। नाम दीर्घः यदि कश्चन वर्तते स्वरः तस्मात् परतः तुगागमः स्यात् इति। तस्मात् परतः यः विद्यमानः वर्तते छकारः दीर्घात् छे परे इत्युक्तं दीर्घात् छे परे तुक् स्यात् इति। सम्यक् कथयति उभयनिर्देशे पञ्चमी निर्देशो बलीयान् इति छकारस्य तुक् अन्तावयवः स्यात्। तत्र इदानीम् अत्र विशिष्टः कश्चन विचारः अग्रे वर्तते। अस्माभिः डहसि धुट् इत्यत्र विचारः पठितः खलु। उभयनिर्देशे पञ्चमी निर्देशो बलीयान् परत्वात् अन्ये तं विचारं भवन्तः स्मरेयुः। तत्र डहसि धुट् तत्र डः इति पञ्चमी सि इति सप्तमी। तत्र पञ्चमी नाम तस्मात् इत्युत्तरस्य इति परत्वात् विद्यमानायाः परिभाषायाः एव बलवत्वं स्वीकुर्मः। अतः डात् परस्य सस्य धुडागमः स्यात् इति तत्र उच्यते स्म। सम्यक् नाम तत्र पञ्चम्याः निर्देशबलात् षष्ठी सप्तमी या वर्तते सा सप्तमी षष्ठ्यर्थं लभते। तद्वत् सैव स्थितिः अत्र अस्ति। दीर्घात् इति पञ्चमी अस्ति। सम्यक् यस्य अनुवर्तनं विधीयते छे इत्यस्य तत्र सप्तमी वर्तते। एवं खलु। तर्हि दीर्घात् इत्यत्र पञ्चमीं श्रुत्वा पञ्चमी नियामिकायाः परिभाषायाः अत्र उपस्थितिः कारणीया वा अथवा तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यस्याः वा उपस्थितिः तत्र भवतु इति चेत् एतावता तु अस्माभिः पठितम् उभयनिर्देशे पञ्चमी निर्देशो बलीयान्। तर्हि अर्थः कः भविष्यति? दीर्घात् छे परे तुक् स्यात् इत्यस्य अर्थः कः? नाम दीर्घात् परस्य छस्य तुक् स्यात्। नाम दीर्घात् परतः यः छकारः वर्तते तस्य तुक् स्यात् इति अर्थः भविष्यति। स तु अर्थः अनिष्टः नापेक्षितः। तत्र अर्थः कः अपेक्षितः? दीर्घः यः वर्तते तस्य दीर्घस्य छकारे परे तुक् भवेत् इति। तर्हि एवं यदि तर्हि उभयनिर्देशे पञ्चमी निर्देशो बलीयान् इत्यस्य का गतिः? अपि च प्रकृते दीर्घात् परस्य छस्य तुक् भवतु इति सूत्रार्थः नापेक्षितः अपि तु दीर्घस्य तुगागमः भवतु छकारे परे इति सूत्रार्थः अपेक्षितः इति एतादृश अर्थकरणे प्रकृते किं विनिगमकं नाम प्रकृते सप्तमी निर्देशस्य बलीयस्त्वस्वीकारे किं विनिगमकम् इत्यादयः प्रश्नाः उत्तिष्ठन्ति। तत्रैव अन्ये प्रश्नाः के नाम तत्र किमर्थं च दीर्घस्य एव तुग्विधानं कर्तव्यं तस्य तु उत्तरं वर्तते। अपेक्षितेषु यदि वयं दीर्घस्य तुग्विधानम् अत्र न कुर्मः छस्य तुग्विधानं कुर्मः तर्हि अपेक्षितेषु रूपेषु
अव्यवस्था भविष्यति, अनिष्टत्वं भविष्यति। तत् अनिष्टत्वं कथं भविष्यति भवन्तः अग्रे ज्ञास्यन्ति एव। उदाहरणाय अग्रे अस्माभिः यत्र रूपं साधयिष्यते तत्र चेच्छिद्यते इति अस्ति रूपं। तत्र चेच्छिद्यते इत्यत्र यस्मिन् क्रियापदे यः छकारः वर्तते तस्मात् परतः तुक् न दृश्यते। पूर्वं नाम चे इत्यस्य यः दीर्घः वर्तते तस्यैव तुक् दृश्यते, छकारस्य तुक् न दृश्यते इति अनिष्टता भविष्यति। तर्हि चेच्छिद्यते इति अनिष्टं रूपं लप्स्यते। तद् कथं लप्स्यते तद् इतोपि अस्माभिः सूक्ष्मतया द्रक्ष्यते अग्रे। परन्तु अत्र समस्या का अस्ति, सा समस्या आदौ अस्माभिः सम्यक् अवगन्तव्या। सरलतया मया विषयः उक्तः, इदानीं विशेषेण व्याख्यामादाय अपि द्रक्ष्यामः। परन्तु तदेव डसि धुट् इत्यत्र तत्र यः विचारः कृतः आसीत् उभयनिर्देशे पञ्चमी निर्देशो बलीयान्, तस्य कश्चन संस्कारः अत्र अपेक्षितः। अस्तु, कथयति उभयनिर्देशे पञ्चमी निर्देशो बलीयान् इति छकारस्य तुक् अन्तावयवः स्यात् इति कथयति। ततश्च तर्हि का अनिष्टता भविष्यति, ताम् अनिष्टतां कथयन्नस्ति। छिद् धातोः यङि अङ्कनीं स्वीकुर्वन्तु, टिप्पणीपुस्तिकायां लिखन्तः गच्छन्तु। काचित् प्रक्रिया अस्ति अत्र, सा निश्चयेन अस्माभिः ज्ञातव्या स्यात्। कथयति ततश्च छिद् धातोर्यङि, छिद् य धातोरेकाचो हलादेः क्रियासंविहारे यङ्, तेन यङ् करिष्यते, पठिष्यते अस्माभिः। तत्सर्वं सद्यः अपेक्षितमेव सूत्रं, तस्य अर्थः इत्यादिकं तत् सद्यः नापेक्षितं। पुस्तके लिखन्तु छिद् य, टिप्पणीपुस्तके। द्वित्वे तेन नाम धातोः द्वित्वं क्रियते। का स्थितिः, छिद् छिद् य, छिद् इत्यत्र दकारः हल्वर्णः अन्ते, हलादिशेषः नाम तत्र प्रथमः छिद् यः अस्ति तस्य छि इति अवशिष्यते। छि छिद् य। अभ्यासचर्त्वे नाम अभ्यासस्य चर्तुं नाम छकारस्य स्थाने चकारः आगच्छति। चि छिद् य। गुणो यङ् लुकोः इति अभ्यासगुणे नाम चि इत्यत्र यः इकारः अस्ति तस्य गुणवर्णः एकारः आगच्छति। चे छिद् य, तङि त प्रत्ययः आगच्छति। चे छिद् ता, मध्ये यक् अपि आगच्छति। चे छिद् य त, त इत्यत्र अकारस्य एत्वं भवति। केन, टित आत्मनेपदानां टेरे। तर्हि का स्थितिः आगता, चे छिद्यते इति स्थितिः आगता। तदेव कथयति व्याख्याता, चे छिद्यते इति स्थिते, नाम एषा स्थितिः या लब्धा छकारस्य अन्तावयवे तुकि। चिन्तयन्तु, अत्र छिद्यते इत्यत्र, चे छिद्यते इत्यत्र यः छकारः वर्तते तस्य छकारस्य अन्तावयवत्वेन तुक् यदि कृतः तर्हि का स्थितिः स्यात्, चे छ त इद्यते। कथयति तस्य श्चुत्वेन चकारे, एवं खलु, स्तोश्चुनाश्चु इत्यनेन तस्य चकारः भविष्यति। का स्थितिः आगता, चे छ च इद्यते। चकारे सति तत्पूर्वस्य छकारस्य खरिच इत्यनेन चर्त्वेन, नाम तस्मात् चकारात् पूर्वं यः छकारः वर्तते तस्य खरिच इत्यनेन चर्त्वेन चकारे सति तर्हि किम् आयातं, चे च इद्यते। मेलनेन किं स्यात्, चेच्चिद्यते इति एकारात् द्विचकारमेव रूपं स्यात्। तत्तु अनिष्टं, तन्नापेक्षितं। छकारो न श्रूयेत, अपेक्षितं किं, चेच्छिद्यते इति छकारयुक्तं रूपम् अपेक्षितम् इत्यत आह। एतादृशी एषा अनिष्टता न प्रसरेत्, तदर्थम् आह। तदर्थं कथयति, किं कथयति, दीर्घस्यायं तुक्, मूले पश्यन्तु, अयं तुक् दीर्घस्य वर्तते, न तु छस्य। तदेव कथयति, नाम तत्र छकारस्य नास्ति, परन्तु नाम चेच्छिद्यते इत्यत्र यः चे इत्यत्र एकारः वर्तते तस्य एव अयं तुक् वर्तते, अथवा अन्येषु अपि उदाहरणेषु, परन्तु छकारस्य नास्ति। अर्थात् उभयनिर्देशे पञ्चमी निर्देशो बलीयान् इति परिभाषा अत्र न प्रवर्तते। अत्र नाम एतया परिभाषया यद् उच्यते पञ्चम्याः एव बलीयस्त्वं भवति, तदत्र न भवति। अत्र सप्तम्याः एव बलीयस्त्वं भवति। अर्थात् छकारे परे दीर्घस्य तुक् इत्येव अत्र अर्थः स्वीक्रियते, न तु
न तु तत्र दीर्घात् परतः विद्यमानस्य छस्य तुक् इति अर्थः अत्र न स्वीक्रियते। सम्यक् कथयति। ततश्च छकारात् प्राक् दीर्घस्य उपरि नाम दीर्घात् परतः दीर्घात् परे आगत्य तुकि नाम दीर्घः कः चे इत्यत्र विद्यमानः एकारः चे छिद्यते इति अवस्थायां का स्थितिः जाता चे त छिद्यते श्चुत्वे तकारस्य श्चुत्वं चे च छिद्यते चेत् छिद्यते इति भवति इति। तर्हि अयं कुतः लब्धः एषः अर्थः नाम एषा इष्टता कुतः लब्धा यदा अस्माभिः दीर्घात् इत्यस्य सूत्रस्य दीर्घस्य तुगागमः भवति छकारे परे इति अर्थः स्वीकृतः। यदि तु दीर्घात् परस्य छकारस्य तुग् भवति इति अर्थं स्वीकुर्मः डहसि धुट् इत्यादिवत् तदा अनिष्टता भविष्यति इति। सम्यक् अग्रे कथयति छकारस्य अर्थात् चेत् छिद्यते इत्यत्र छकारस्य खरपरकत्वाभावात् चर्त्वन्न भवति नाम चे च छ इद्यते नाम अत्र छकारः यः अस्ति तस्मात् परतः खर् नास्ति तस्मात् परतः कः अस्ति इकारः अस्ति। अतः खरपरकत्वाभावात् चर्त्वन्न भवति इति चकारात् छकारस्य श्रवणं निर्बाधम् नाम यः चेत् छिद्यते तत्र यः चकारः अस्ति तस्मात् परतः यः छकारः अस्ति तस्य श्रवणम् अत्र भवत्येव तत्र या कापि बाधा नास्ति क्लेशः एव नास्ति। यतः छकारात् परतः तु इकारः अस्ति तस्य छकारस्य चर्तुं यदि कर्तव्यं तर्हि ततः परतः खर अपेक्षितं खलु कस्य कृते खरिच इति सूत्रस्य कृते। तत् किं कथयति खरिपरे झलाञ्चरः स्युः इति तत् कथयति। समीचीनम् अस्तु एतावान् विचारः कृतः। अत्र इदमपि अस्माभिः विचारितं यद्भोः प्रकृते नाम दीर्घस्य एव अयं तुक् भवति परन्तु छस्य तु अयं तुक् न भवति। छस्य तुकि अनिष्टता भवति चेच्छिद्यते इति अनिष्टं रूपं लभ्यते दीर्घस्य तुकि सति तु चेच्छिद्यते इत्येव रूपं लभ्यते इति विचारितं। परन्तु तत्र इदानीं पूर्वपक्षी पृच्छति किं भोः अयं सिद्धान्तः किं भवतः गृहे आकाशात् पतितः वा अर्थात् केन प्रामाण्येन भवता एवम् उच्यते। नाम पूर्वं तु डहसि धुट् इत्यत्र स्वयम् उक्त्वा आगतवान् उभे निर्देशे पञ्चमीनिर्देशो बलीयां परत्वात्। तर्हि अत्र पञ्चमीनिर्देशस्य बलीयत्वस्य कुतः अस्वीकारः कुतश्च सप्तमीनिर्देशस्य एव बलीयत्वस्य अत्र स्वीकारः कथम् अत्र विपरीतं कार्यमिदं भवता आगत्य कृतम्। अतः यद्भवान् एतत् कथयन् अस्ति किं दीर्घस्य अयं तुक् न तु छस्य इत्यत्र प्रामाण्यं किं तदेव अवतरणिकायाम् अस्य विचारस्य अवतरणिकायां व्याख्याता कथयति ननु दीर्घस्यायं तुगिति कुतः तुगिति कुतः इत्यतः नाम तत्र किं प्रमाणम् इति तत्र किं विनिगमकम् इति चेत् तिष्ठ अस्ति प्रमाणं तत्र श्रोतव्यम् इतोपि भवता। तर्हि तस्य कृते कथयति व्याख्याता किं पश्यन्तु आम् सेनेति मूले पश्यन्तु सेनासुराच्छाया इति ज्ञापकात् एतत् सूत्रम् एवं भवति कथं विभाषा सेनासुराच्छाया शाला निशानां समासेषु इदं सूत्रं पठिष्यते। तत्र सूत्रकारस्य इदं सूत्रम् इदं वचनम् अर्थात् तेन इदं सूत्रम् उक्तं वर्तते। भवन्तः यदि तत्र अष्टाध्याय्यां द्वितीयाध्यायस्य चतुर्थपादस्य पञ्चविंशतितमं सूत्रं पश्यन्ति तदा ज्ञायते विभाषा सेनासुराच्छाया शाला निशानाम् इति सूत्रस्य दर्शनम् अवश्यं कुर्वन्तु समग्रस्य अष्टाध्यायीम् उद्घाट्य। तस्य अर्थः उदाहरणानि तत्सर्वमपि सद्यः नापेक्षितम्। नपुंसकलिङ्गत्वं तेन विकल्पेन विधीयते अग्रे तत् पठिष्यते अस्माभिः। अस्तु अत्र अवधानं क्व कर्तव्यं सुराच्छाया इत्यत्र अवधानं कर्तव्यं।
सुराच्छाया इत्यत्र राच्छा अनयोः मध्ये यः चकारः दृश्यते खलु, सः चकारः तत्र तुकः सकाशात् लब्धः, अर्थात् तुगागमः तत्र कृतः वर्तते। तस्मात् चकारात् पूर्वं कः अस्ति? दीर्घः अस्ति। कः सः? आकारः अस्ति। कस्मात् परतः वर्तते? रेफात् परतः वर्तते। सम्यक्। ततः परतः छाया इत्यस्य छकारः अपि अस्ति वा न वा? अतः प्रकृते यदि पञ्चम्याः एव निर्देशः बलीयः अभविष्यत् तर्हि सूत्रकारः तुकः विषये दीर्घस्य तुगागमं न करोति स्म, परन्तु छकारात् परतः तुगागमं करोति स्म। तर्हि सुरा छ तुक् आया, नाम पश्यन्तु किं भवति स्म। तर्हि लिखन्तु टिप्पणीपुस्तिकायां। सुरा छ तुक् आया, तुकः किम् अवशिष्यते? त। सुरा छ त आया। सम्यक्। तकारस्य तत्र चर्तुं श्चुत्वं स्तोश्चुनाश्चुः इत्यनेन तदेव यथा चेच्छिद्यते इत्यत्र आपत्तिः खलु, तद्वदत्र। अतः पश्यन्तु, सुरा छ च आया, खरिच इत्यनेन चकारस्यापि चकारः। सुरा च आया, सुरा चाया इति भवति स्म, परन्तु तेन तथा न प्रयुक्तं। सः तत्र छकारस्य तुगागमं न कृतवान्, सः तत्र दीर्घस्य तुगागमं कृतवान्। तर्हि अधुना भवान् वदतु भोः पूर्वपक्षिन्, तर्हि सूत्रकारेण किम् अत्र पञ्चम्याः निर्देशः स्वीकृतः वा सप्तम्याः निर्देशः स्वीकृतः वा इति चेत् सत्यं, सप्तम्याः एव निर्देशः स्वीकृतः। अतः सूत्रकारस्य इदं वचनमेव तत्र ज्ञापकं भवति यत् तुकः विषये उभयनिर्देशे पञ्चमी निर्देशो बलीयान् इति न प्रवर्तते। दीर्घात् यदा छकारे परतः तुकः प्रसङ्गः भवति तदा दीर्घस्य एव तुगागमः भवति छकारे परतः, न तु दीर्घात् परस्य छकारस्य तुगागमः भवति इति अस्ति अत्र विशेषः। अतः सूत्रकारस्य वचनमेव तत्र प्रमाणं भवति। तस्य वचनप्रामाण्यमादाय एव अस्माभिः अत्र अयं निश्चयः स्वीकृतः वर्तते। अस्माकं गृहे आकाशात् किमपि न पतितं वर्तते, सर्वं वयं प्रामाण्यमादाय एव व्यवहरामः। मुनित्रयस्य अभिप्रायात् बहिः न गच्छामः। समीचीनम्। अग्रे किं कथयति व्याख्याता इति पश्यामः। उत्तरसूत्रे पदान्तदीर्घात् चेच्छिद्यते अधुना उदाहरन् अस्ति। ज्ञापकविषयः समाप्तः। चेच्छिद्यते यदस्माभिः साधितं तद् सत्यम्। इदानीं ज्ञापकम् आदाय एव अग्रे चेच्छिद्यते इति उदाहरणं यच्छन्नस्ति। कथयति उत्तरसूत्रे पदान्तदीर्घात् छे तुगविकल्पविधानात् इदं सूत्रम् अपदान्तविषयम् इति अभिप्रेत्य उदाहरति चेच्छिद्य इति। नाम अग्रे यत् सूत्रं वर्तते पदान्ताद् वा, तेन तु पदान्ते विद्यमानस्य दीर्घस्य विकल्पेन तुगागमः वक्ष्यते। अतः प्रकृतसूत्रस्य तादृशमेव उदाहरणं सम्भवति यत्र दीर्घः पदस्य अन्ते न भवति, पदमध्ये एव भवति। अतः तादृशम् उदाहरणं चित्वा एतेन ग्रन्थकारेण अत्र आनीय प्रदत्तं, यस्मिन् दीर्घात् परतः छकारः तादृश्यां स्थितौ स्यात् यत्र सः दीर्घः वर्णः पदस्य अन्ते न स्यात्। अतः यङन्तप्रयोगम् आदाय अत्र चेच्छिद्यते इति उदाहरणम् उपस्थापितवान्। अतः दीर्घात् इत्यस्य तादृशम् उदाहरणं न कदापि भविष्यति यत्र पदस्य अन्ते आकारः दीर्घः स्यात्। यतः पदस्य अन्ते विकल्पार्थं तु अग्रिमं सूत्रम् अत्र वर्तते इति स्पष्टताम् अकार्षीत् व्याख्याता। समीचीनम्। एवञ्च एतावता तत्र दीर्घात् इति सूत्रस्थः विशेषः अपि अत्र सम्पन्नः भवति। तदेव उभयनिर्देशे पञ्चमीनिर्देशो बलीयान् इति विचारः यः अस्माभिः डहसी धुट् इत्यत्र कृतः, सः
पुनः यदि अत्र भ्रमः इतोपि अवगमनाय जायमानमस्ति तर्हि पुनः तत्र एकवारं दृष्ट्वा आगन्तव्यं, सर्वापि स्पष्टता अत्र भवति। अतः एव ते विषयाः तत्र तत्र व्याख्यात्रा पूर्वं मूले अनुक्ताः अपि यदि उच्यन्ते तत्रापि अवधानं कर्तव्यं भवति। विस्तरेण तत्र विशेषेण अवधानं यदि न जातं तर्हि अधुना वा गत्वा तत्र दृष्ट्वा पुनः अत्र आगम्यते यदि पुनः पूर्णतया स्पष्टता भवति, भवतु नाम। तर्हि मित्राणि, इदानीं वयं हल् सन्धिप्रकरणस्य अन्तिमं सूत्रं पठामः। तच्च एवं वर्तते। पदान्ताद्वा, सूत्रे द्वे पदे स्तः। पदान्तात् पञ्चमी विभक्तेः एकवचनं, वा इति अव्ययपदं, ह्रस्वस्य पिति कृति तुक इत्यस्मात् तुक अनुवर्तते, छे च इत्यस्मात् छे अनुवर्तते, दीर्घात् इति सर्वमपि सूत्रम् अनुवर्तते। तदेव व्याख्याता कथयति तुक् छे दीर्घात् इत्यनुवर्तते, नाम एतेषाम् अनुवर्तनम् अत्र भवति इति। तदाह किमाह सूत्रार्थं पश्यन्तु। दीर्घात् पदान्तात् इत्यादिना मूले उक्तं दीर्घात् पदान्तात् छे परे तुक् स्यात्, तर्हि अत्रापि स एव अर्थः, दीर्घस्य एव अयं तुक्। तदेव व्याख्याता कथयति किम्, अयमपि तुक् दीर्घस्य एव न तु छस्य उक्तज्ञापकात्। किं ज्ञापकं? विभाषा सेनासुराच्छाया शाला निशानाम् इति ज्ञापकबलात्। तुकः विषये उभयनिर्देशे पञ्चमीनिर्देशः निर्देशो बलीयान् परत्वात् इत्यस्याः परिभाषायाः अप्रवृत्त्या तत्र पूर्वं शास्त्रम् अर्थात् तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यस्य एव बलीयस्त्वं भवति। सम्यक्, अस्मात् ज्ञापकात्। तर्हि उदाहरणानि पश्यामः। किम् उदाहरणमस्ति? लक्ष्मीच्छाया, लक्ष्मीछाया। लक्ष्म्याः छाया, लक्ष्मीछाया, उभयत्रापि स्थितिः का? लक्ष्मीछाया इति, एवं खलु? तर्हि तत्र पदद्वयमस्ति। लक्ष्मी इति एकं पदं वर्तते, छाया इति अपरं पदं वर्तते। समासः एषः। समासे पूर्वं विद्यमानम् अपि पदं भवति, उत्तरतः विद्यमानमपि पदं भवति। द्वयोः पदयोः सम्मेलनेन एकं समस्तपदं निर्मीयते विभक्तिलोपादिकं कृत्वा। यद्यपि आहत्य इदं समस्तपदमेव, परन्तु द्वाभ्यां पदाभ्याम् अस्य निर्माणं कृतं वर्तते इति कृत्वा लक्ष्मी इत्यपि पदत्वं भजते, छाया इत्यपि पदत्वं भजते। कुतः पदत्वं? लक्ष्मी इत्यत्र तर्हि सुप् कुतः न श्रूयते इति चेत् लक्ष्म्याः छाया लौकिकविग्रहः, लक्ष्मी ङश्छायासु अलौकिकविग्रहः। षष्ठीसमासः प्रातिपदिकसंज्ञा सुब्लुक्। सुब्लुक् अर्थात् लक्ष्मी इत्यत्र विद्यमानः ङस् इत्यस्मात् अग्रे विद्यमानः ङस्, छाया इत्यत्र च विद्यमानः यः सुप्रत्ययः, अनयोः द्वयोः लुक् भवति इति खलु। तर्हि प्रत्ययलक्षणत्वेन अत्र सः सुप्, तस्य तत्र लक्षणं, तत्र सः सुप् तत्रैव तिष्ठति। समीचीनम्। अतः सुबन्तत्वात् लक्ष्मी इत्यस्य पदत्वमपि वर्तते। पदत्वं यदि अस्ति तर्हि अस्य अन्ते ईकारः अपि दीर्घः वर्तते। सः दीर्घः पदस्य अन्ते लब्धः यदि, तर्हि पदान्ताद्वा इत्यनेन तत्र विकल्पेन तुक् भवति। तुकि सति तस्य तत्र जष्ट्वेन ततः श्चुत्वेन ततः चर्त्वेन या प्रक्रिया पूर्वं दृष्टा अस्माभिः सा सर्वापि प्रक्रिया अत्र भवति। स्वच्छाया इत्यत्र यथा दृष्टं तद्वदत्रापि। अतः लक्ष्मीच्छाया इति रूपं तत्र सिद्धं भवति। पक्षे यत्र तुक् न भवति तत्र तु लक्ष्मीछाया इत्येव रूपं भवति। बालिकानां छात्रावासः, बालिकाच्छात्रावासः अथवा बालिकाछात्रावासः, एवं रीत्या अपि तत्र अन्यानि अपि उदाहरणानि अस्माभिः अत्र चिन्तयितुं शक्यन्ते। समीचीनम्। एवञ्च एतावान् विषयः एतत् सूत्रगतः अत्र भवति। व्याख्याता कथयति इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदी व्याख्यायां
बालमनोरमायां हल् सन्धिप्रकरणं समाप्तम्। मूले च लिखति इति हल् सन्धिप्रकरणम्। एतावता अस्माभिः हल् सन्धिप्रकरणस्य अपि अत्र उपसंहरणं क्रियते। तर्हि मित्राणि, श्चुत्वादारभ्य अत्र तुकविधानं यावत् मध्ये अस्माभिः बहवः विचाराः अत्र दृष्टाः, विशिष्टाः हल् सन्धिविषयाः सिद्धान्ताः ज्ञाताः। तान् सिद्धान्तान् भवन्तः सिंहावलोकनपूर्वकमपि क्रोडीकुर्वन्तु। अस्माभिः अस्मिन् प्रकरणे किं किं पठितं, के भेदाः, के उपभेदाः हल् सन्धिप्रकरणस्य पठिताः। तदा व्यवहारकाले सहसः प्रयोगः यदा दृष्टः भवति तत्र काचित् कल्पना आगच्छति, आम् मया एषः विषयः तत्र पठितः, अस्य नियमः सः वर्तते। अतः प्रयोगविषये यदि काचित् जिज्ञासा अथवा शङ्का उपस्थिता भवति चेदपि वयं तत्र अस्माकं कृतस्वाध्यायसंस्कारवशात् तत्र स्वयमेव पुनः शास्त्रं दृष्ट्वा निर्णयं कुर्मः यत् आम् अयं प्रयोगः साधुः, अयम् असाधुः, अत्र एतेन प्रवर्तितव्यम्, एतेन वा प्रवर्तितव्यम् इति। एवञ्च हल् सन्धिप्रकरणस्यास्य 23 पाठः, अन्तिमः पाठः च यः सः अपि अत्र सम्पन्नतां गतः। सम्पन्नतां च गतमिदं प्रकरणं श्वः आरभ्य अथवा पाठादारभ्य वयं विसर्गसन्धिप्रकरणस्य आरम्भं कुर्मः। विसर्गसन्धिं वयं पठिष्यामः। समीचीनम्। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।